ओम मुनित्रयं नमस्कृत्य तुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र स्त्रीप्रत्ययप्रकरणं पठन्तः स्मः। प्रकरणस्य अस्य अस्माकं क्रमे तत्र 12 पाठः गतपाठः प्रवृत्तः। अस्मिन् 12 पाठे वयं भस्त्रेषाजाज्ञाद्वास्वानैपूर्वाणामपि इति सूत्रस्थान् कांश्चन सैद्धान्तिकान् पक्षान् पठितवन्तः। तत्र सर्वादौ तावत् तदन्तविधिना एव सिद्धे नैपूर्वाणामपि इति पदस्य ग्रहणं स्पष्टतार्थमेव इति तत्र भाष्यं कथयति इति स्मृत्वा तदनन्तरं भस्त्राग्रहणम् उपसर्जनार्थं, यतोहि तत्र अभाषितपुंसकाच्च इति अग्रे यत् सूत्रं पठिष्यते तेनैव सूत्रेण प्रकृते इत्वस्य विकल्पः भवति। अतः भस्त्राग्रहणं किमर्थं कर्तव्यम् इति चेत् उपसर्जनार्थम् इत्युक्तम्। उपसर्जनत्वं यदा भस्त्रा इति शब्दस्य भवति तत्रापि विकल्पेन इत्वं स्यात् तदर्थम्। तत्सम्बद्धञ्च उदाहरणं निर्भस्त्रका निर्भस्त्रिका इति अग्रे मूले एव वक्ष्यते इत्यपि उक्तम्। तदनन्तरम् एषा द्वा इत्यनयोः द्वयोः शब्दयोः ग्रहणं तु सूत्रे यत् कृतं वर्तते तत्र एषका एषिका द्वका द्विका इति रूपाणि अग्रे साधयिष्यन्ते। परन्तु अत्र सिद्धान्तः कः पठितः इति चेत् यदि एषका द्विका इति आभ्यां शब्दाभ्यां पूर्वं किञ्चन शब्दान्तरं भवति तर्हि तस्य शब्दान्तरस्य सत्त्वे सति अत्र इत्वं न भवति। अर्थात् पूर्वपदम् आभ्यां शब्दाभ्यां यदि किमपि भवति एषा द्वा तदा कात् पूर्वस्य अकारस्य इत्वं न भवत्येव। अतः तत्र उक्तं कारणमपि उक्तम्। अन्तर्वर्तिनीं नाम समासावस्थायां या विभक्तिः लुप्ता भवति अन्तर्वर्तिनीं विभक्तिम् आश्रित्य असुपः इति प्रतिषेधात् इति। नाम अन्तर्वर्तिन्याः विभक्त्याः यदि समाश्रयणं क्रियते यदा क्रियते तत्र अन्तरङ्गानपि बहिरङ्गो रुग्बाधते इति त्यदाद्यत्वादिभ्यः अपि पूर्वं बहिरङ्गः लुक् प्रवर्तते इत्युक्तम्। अतः तत्र लुकि सति प्रत्ययलक्षणत्वं समाश्रित्य तदेव अन्तर्वर्तिन्याः विभक्त्याः आश्रयणं कृत्वा ततः सुपः परतः टाप् लभ्यते इति कृत्वा तत्र इदाप्यसुपः इत्यस्यापि अनुवृत्तिः भवत्येव इत्युक्तम् एव एतत् सूत्रं प्रति अपि। अतः असुपः इति प्रतिषेधसामर्थ्यात् प्रकृते इत्वं न भवति, अपि तु अनेशका परमैशका अद्वके परमद्वके इत्यादीन्येव रूपाणि तत्र भवन्ति इत्युक्तम्। ततः तत्र स्वशब्दविषये कश्चन विशेषः आरब्धः। तत्र उक्तं स्वशब्दग्रहणं संज्ञोपसर्जनार्थम् इति। एवं खलु स्वशब्दः यः वर्तते सः संज्ञाभूतः यदा भवति अथवा उपसर्जनभूतः यदा भवति तदा अपि तस्य
इत्वं भवतु तदर्थम् इति। अस्मिन् विषये अस्माभिः तत्र व्याख्यायां कश्चन विचारः आरब्धः। तत्रैव तस्मिन् विचारे एव वयं स्मः। तत्र एकवारं पुनः सर्वान् पक्षान् स्मरन्तः अग्रे गमिष्यामः। स्यादेतत् इत्यतः आरभ्य व्याख्यां पुनः पठामः। तत्र उक्तम् आत्मा आत्मीय ज्ञातिवाची ज्ञातिधनवाची स्वशब्दः। तत्र ज्ञातौ आत्मनि च पुल्लिङ्गः एव। आत्मीये तु विशेष्यनिघ्नः स्त्रीलिङ्गः, धने तु पुंनपुंसकलिङ्गः। स्वो ज्ञातावात्मनि स्वं त्रिष्वात्मीये स्वो स्त्रियां धने इति कोशात्। यदा तु स्त्रीव्यक्तिविशेषस्य स्वशब्दः संज्ञा तदापि स्त्रीलिङ्गः। तत्र स्वमज्ञातिधनाख्यायाम् इत्युक्तेः ज्ञातिधनवाचित्वे सर्वनामत्वं नास्ति। आत्मीयवाचिनः एव सर्वनामता साप्युपसर्जनस्य एव भवति। अनुपसर्जनस्य एव भवति। संज्ञोपसर्जनीभूतास्तु न सर्वादयः इत्युक्तेः इति स्थितिः। तत्र आत्मीयायां वाच्यायां सर्वनामत्वात् अकचि टापि प्रत्ययस्थातकात् इति नित्यम् इत्वे स्विका इत्येव इष्यते। तत्तु न युज्यते। कुतः? भस्त्रीषाजाज्ञा इत्यादिना इत्वविकल्पस्य दुर्वारत्वात्। नाम अत्र इत्वस्य विकल्पः भवति। अतः नित्यतया स्विका इत्येव रूपं कुतः आनयेम? अतः तत्र उक्तं न च अत्र अकज अकारस्य आत्स्थानिकत्वाभावात् नायम् इत्वविकल्पः इति वाच्यम्। येषाम् अतः इद्वा स्यादिति विवरणवाक्ये आतः इति अनुवृत्तेः अदर्शनात् इत्यतः स्वशब्दग्रहणं संज्ञोपसर्जनार्थम् इति। एवं खलु? नाम स्वशब्दः यः वर्तते सः यदा संज्ञाभूतः वर्तते अथवा उपसर्जनभूतः भवति तदैव तस्य इत्वविकल्पः, नान्यथा अन्यथा तु स्विका इत्येव रूपं भवति इति भावः। ततः अग्रे उक्तं स्वशब्दस्य सर्वनामत्वाभावात् अकजभावे स्त्रियाण्टापि सौकृते स्वार्थिकप्रत्यये उक्तरीत्या अन्तरङ्गानपि विधिहीन् बहिरङ्गो बाधते इति परिभाषया हल्यादिलोपं बाधित्वा प्रातिपदिकावयवत्वात् सोर्लुकी केणः इति ह्रस्वे कप्रत्ययान्तात् पुनष्टापि स्वका शब्दः। एवं खलु? एतत् कदा उच्यमानं वर्तते? सर्वनामत्वाभावात्। नाम संज्ञात्वेन अथवा संज्ञात्वेन इदम् उच्यमानं वर्तते। तत्र च उपसर्जनत्वेन अग्रे अपरम् उदाहरणं दत्तं। निर्गता स्वस्या इति विग्रहे निरादयः क्रान्ताद्यर्थे पञ्चम्या इति समासे सुब्लुकि गोस्त्रियोरुपसर्जनस्य इति ह्रस्वे टापि सुपि स्वार्थिके कप्रत्यये केणः इति ह्रस्वे पुनष्टापि निस्वका शब्दः। कथयति एतद्वयमेव भस्त्रैषाजाज्ञा इति स्वशब्दस्य उदाहरणं। तर्हि अत्र एकः यः स्वका इति शब्दः साधितः, निस्वका इति च अपरः शब्दः साधितः इत्येव तत्र भस्त्रैषाजाज्ञा इत्यस्य उदाहरणं भवति। तत्र यस्तु सर्वनामशब्दः सर्वनामत्वं भजते स्व इति शब्दः तत्र तु नित्यतैव इत्वं भवति। तत्र तु प्रत्ययस्थातकात् पूर्वस्यादिदाप्यसुपः इत्यनेन इत्वे सति
नित्यतयैव इत्युक्ते सति स्विका इत्येव रूपं भवति इति एतावान् विषयः अस्माभिः तत्र गते पाठे श्रुतः पठितः। अयम् अस्माकं क्रमे 12 पाठः स्त्रीप्रत्ययप्रकरणस्य प्रवृत्तः। अधुना तावत् स्त्रीप्रत्ययप्रकरणस्यास्य अस्माकं क्रमे 13 पाठः आरब्धः भवति। त्रयोदशस्य पाठस्य अस्य आरम्भे वयं तदेव व्याख्यायाम् अग्रिमां पङ्क्तिम् अनुसरामः। ततः मूलं पश्यन्तः सर्वानपि सिद्धान्तान् स्पष्टीकुर्वन्तः अग्रे गमिष्यामः। अग्रे कथयति आत्मीयायां तु स्वशब्दः न संज्ञाभूतः इत्येवं खलु। तत्र पूर्वमुक्तं खलु ज्ञातिधनवाचित्वे सर्वनामत्वं नास्ति इत्युक्तम्। आत्मीयवाचिनः एव सर्वनामतः तत्र बुद्धिः अपि कर्तव्या। प्राक्तनं सर्वं विषयं बुद्धौ स्थापयद्भिः इदानीम् अग्रिमा पङ्क्तिः पठनीया। आत्मीयायां तु स्वशब्दः न संज्ञाभूतः एवं खलु। अग्रे उक्तं नाप्युपसर्जनीभूतः इति नोदाहरणम्। अतः तत् अस्य सूत्रस्य उदाहरणं न भवति। परन्तु इदानीं जिज्ञासा जायते कथमेवम् एतादृशं व्याख्यानं कुतः क्रियते अथवा एतादृशव्याख्याने कर्तव्ये नाम यत्र संज्ञाभूतः अथवा उपसर्जनीभूतः भवति स्वशब्दः भस्त्रिषाजाज्ञाद्वा स्वा इति सूत्रे पठितः यः स्वशब्दः स्त्रीलिङ्गे सः नाम तत्र तस्य यदा संज्ञात्वं गौणत्वं वा भवति तदैव गौणत्वं नाम उपसर्जनत्वं संज्ञात्वम् उपसर्जनत्वं वा भवति तदैव तत्र विकल्पेन इत्वं यदा तु अनुपसर्जनत्वं भवति सर्वनामसंज्ञात्वं भवति तदा तु भस्त्रिषाजाज्ञा इत्यादि सूत्रस्य तद् उदाहरणमेव न भवति इति कथमुच्यते इति जिज्ञासा अधुना जायते। तत्र कथयति कुत इत्येन व्याख्याता एव अग्रे आरभते विषयं। कुत इत्यत आह नाम कथमिदमुच्यते तत् कथयति। इह हीति मूले पङ्क्तिः द्रष्टव्या। इह हि आतः स्थाने इत्यनुवृत्तं स्वशब्दस्य आतः विशेषणम् इत्यस्ति। नाम आतस्थाने उदीचामातस्थाने एकपूर्वायाः ततः आतः स्थाने इत्यनुवर्तते तदनुवृत्तं स्वशब्दस्य आतः विशेषणं स्वशब्दः यः वर्तते तस्य यः आकारः वर्तते तस्य विशेषणं भवति। कथयति न तु द्वयोः अग्रिमायाः पङ्क्तेः पुनः पूर्वपक्षम् अथवा अवतरणिकाम् उपस्थाप्य अग्रे कथयिष्यामः अथवा ततः प्राक्तनं विषयम् एतां पङ्क्तिमेव व्याख्यातुः अनुसारमपि पठित्वा अग्रे गच्छामः। तर्हि आतः इति यदनुवर्तते तद् स्वशब्दात् विहितः यः आ अर्थात् टाप् अथवा यः कोऽपि आप् तस्य विशेषणं भवति। तदुक्तम् अग्रे इह अर्थात् व्याख्यात्र इह इत्यस्य अर्थः उच्यमानः वर्तते। इह भस्त्रिषाजाज्ञा इति सूत्रे इत्यर्थो भवति कस्य इह इत्येतस्य। अग्रे कथयति उदीचाम् इति पूर्वसूत्रात् आतः स्थाने इत्यनुवृत्तम् तच्च स्वशब्दस्य एव अतः विशेषणम्। स्वशब्दे यः अत् वर्तते तस्य एव विशेषणं भवति नाम आ एतस्य केणः इत्यनेन आगतः यः तदेव ध्वनयति इति भावः।
कथयति एवञ्च स्वशब्दस्य आत् स्थानिकस्य, नाम स्वशब्दे यः अकारः वर्तते सः केणः इत्यनेन आ इत्यस्य स्थाने ह्रस्वत्वेन आगतः वर्तते, तादृशस्य अतः इद्वा स्यादिति लभ्यते। नाम अकारस्य स्थाने इत् भवति इति अर्थः लब्धः भवति। कथयति एतद्विशेषविवक्षया एव येषाम् अतः इद्वा स्यात् इति विवरणवाक्ये आतः स्थाने इत्यस्य अनुवृत्तिर्न प्रदर्शिता इति भावः। वा न वा? तस्य अनुवृत्तिः अत्र न प्रदर्शिता। एवं खलु? तर्हि नाम एतादृशः ह्रस्वः क्व लब्धः भवति? अत्र नाम एतस्याः पङ्क्तेः अभिप्रायः, एतस्याः पङ्क्तेः कथनस्य अभिप्रायः कः अस्ति? अत्रैव रहस्यमस्ति। अपि च एतादृशी अनुवृत्तेः एतादृशः सम्बन्धः व्याख्यानात् क्रियते, लक्ष्यानुरोधेन च व्याख्यानं भवति। व्याख्यानतः विशेषप्रतिपत्तिः न हि सन्देहात् लक्षणम् इति उच्यते खलु। व्याख्यानं च लक्ष्यानुसारि भवति, लक्ष्यं दृष्ट्वा क्रियते। तत्र अस्माभिः रूपद्वयं साधितं खलु। संज्ञायां स्वका, पुनः उपसर्जनत्वे निस्वका। तत्र अवधानं कृतं स्यात् भवद्भिः। ककारात् पूर्वं विद्यमानः अकारः आतः स्थाने आगतः वर्तते। समीचीनं। तर्हि तदेव किमुक्तं? स्वशब्दस्य अतः विशेषणम् इति मूले उक्तं। मया पूर्वम् आतः इत्युक्तं खलु, न तथा न। स्वशब्दस्य अतः विशेषणं नाम आतः स्थाने आगतः यः अकारः तस्य विकल्पेन इत्वम्। अतः संज्ञायां तथा भवति। यदि तत्र सर्वनामसंज्ञा नास्ति, सर्वनामसंज्ञा नास्ति चेत् अकजपि न भवति। वा न वा? कप् प्रत्ययः भवति। सा सर्वापि अस्माभिः प्रक्रिया दृष्टा। एवं खलु? अतः तत्र केणः इत्यस्य प्रवृत्तिः भवति। यतः तावन्ता तत्र कप् प्रत्ययः भवति। सर्वनामसंज्ञायां तु तथा नास्ति, तत्र तु अकजप्रत्ययः भवति। वा न वा? स्वका ततः टाप् आयाति। एवं खलु? तत्र ककारात् पूर्वं विद्यमानः आकारः यः वर्तते, सः अकारः यः वर्तते, सः अकारः आतः स्थानात् न लभ्यते इति कृत्वा विकल्पेन इत्थमपि न भवति इति रहस्यमस्ति। परन्तु सर्वम् अपि पूर्वं गतसूत्रद्वयं त्रयं यत् पठितं, तेषु सूत्रेषु उक्तः सर्वोऽपि विषयः अत्र युगपत् अस्माभिः बुद्धौ स्थापनीयः भवति। तदैव प्रकृतस्थले पूर्णतया स्पष्टता जायते। समीचीनम्। इति कश्चन विशेषः अत्र वर्तते। सम्यक्। ततः अग्रे किमुक्तमिति चेत् एतदपि स्पष्टीकृतं। नाम अतः एव तत्र सर्वोऽपि सूत्रार्थः नोक्तः मूले। विवरणवाक्यं नाम सूत्रार्थः इति तदेव उक्तं खलु व्याख्यातः। नाम एतद्विशेषविवक्षयैव येषाम् आतः इद्वा स्यादिति विवरणवाक्ये आतः स्थाने इत्यस्य अनुवृत्तिर्न प्रदर्शिता इति भावः। सम्यक्। ततः न तु द्वैषयोरिति अग्रे उक्तं खलु मूले। न तु द्वैषयोः असम्भवात्। नाम आतः इति स्वशब्दस्य अतः विशेषणं भवति। सम्यक्। द्वा एषा द्वैषे अनयोः द्वयोः शब्दयोः विशेषणं न भवति। किम्? आतः स्थाने इति तदेव कथयति। कुतः? तत्र मूले उक्तमेव असम्भवात्। न तथा स्थितिरेव न उपलभ्यते। तादृश्याः स्थितेः सम्भवः एव न भवति यत् तत्र आतः स्थाने अकारः आगच्छेत्।
तदेव कथयति अग्रे। द्वा एषा इत्येतयोः तु विषये आतः स्थाने इति न सम्बध्यते इत्यर्थः। कुतित्यताः असम्भवात् इति। असम्भवोऽपि कथं तद्बोधयति प्रायः अग्रे पश्यामः। एषा द्वा इति सर्वाद्यन्तरगणत्यदादित्वप्रयुक्तसत्त्वादिनिर्देशेन सर्वनामत्व आवश्यकत्वात् अकच्च एव। सर्वनामत्वात् अकच् प्रत्ययो भवति तत्र, वा न वा? कथयति तदकारस्य नाम अकचः यः अकारः अस्ति आतस्थानिकत्वस्य अप्रसक्तेरिति भावः। तत्र आत्स्थानिकः यः अकारः नाम तत्र यः अकारः वर्तते, अकचः अकारः यः वर्तते, सः तु आकारस्य स्थाने नागतः भवति खलु। आदौ तत्र टा विधीयेत, तदनन्तरं स्वार्थिकः कश्चन कप्रत्ययः स्यात्, ततः पूर्वं विद्यमानस्य आ इत्येतस्य ह्रस्वत्वादिकं स्यात् इति तु किमपि नास्ति एव खलु, वा न वा? एवं खलु इति उक्तं। ततः अग्रे उक्तं नाप्यन्येषामिति। आतः स्थाने इति स्व इत्यनेन सह सम्बध्यते इत्युक्तम्। अपि च द्वा एषा एताभ्यां तु न सम्बध्यते। अन्ये ये अवशिष्टाः, तर्हि अन्ये सर्वेपि खलु स्व इति विहाय, तर्हि स्व इत्यनेन सह एव आतस्थाने इति सम्बध्यते इति भावः। एवं खलु। तस्मात् अयं सिद्धान्तः अत्र निर्गतः भवति अथवा लब्धो भवति। उपसर्जनत्वं यदा स्व इत्यस्य भवति अथवा संज्ञात्वं भवति तदैव एतद् द्वयं सूत्रस्य उदाहरणत्वेन भवति। अन्यथा अनुपसर्जनत्वे सति तु नाम सर्वनामसंज्ञायां सत्यां तु गौणत्वं न भवति, इत्थं न भवति इति। नाम अस्य सूत्रस्य उदाहरणत्वेन सः शब्दः न भवति इति भावः। अस्तु, नान्येषाम् इत्युच्यते। अन्येषाम् अपि आतः स्थाने इति विशेषणं न भवति। उक्तं कुतः? मूले अव्यभिचारात्, तद् व्याख्यातक्रमेण वदिष्यति। ततः पूर्वं कथितं नाम अन्ये के अवशिष्टाः कथयति भस्त्राजाज्ञाशब्दानामपि आतः स्थाने इति विशेषणं नेत्यर्थः। नाम तेषामपि विशेषणमिदं न भवति आतः स्थाने इति पदं, नाम तैः सह अपि न सम्बध्यते, अथवा इदं तत्र एषा अनुवृत्तिः न सम्बध्यते इति भावः। तदेव कुतः इत्यतः तत्रापि जिज्ञासा भवति खलु, कुतः न सम्बध्यते, कुतः न विशेषणम् इति चेत् अव्यभिचारात् इति। एवं खलु। नाम तत्र यः कोऽपि व्यभिचार एव न जायते भोः, या कापि समस्या एव तत्र न भवति। नाम आतस्थाने इति विशेषणं भवति चेदपि तत्र क्लेशो नास्ति, भवति चेदपि क्लेशो नास्ति। व्यभिचारो नाम साध्यतावच्छेदकावच्छिन्नप्रतियोगिताभाववद्वृत्तित्वं इति उच्यते। व्यधिकरणधर्मावच्छिन्ना भावचिन्तामणिः सः एवं रीत्या तत्र कोशादिषु अथवा न्यायशैल्या वक्तुं शक्यते। सामान्यतया उच्यते इति कदाचारविशेषः, भ्रष्टाचारविशेषः अथवा प्रकृतव्याकरणशास्त्रे अनिष्टत्वं। यः कोऽपि व्यभिचारः नास्ति, नाम यत्किमपि अनिष्टत्वं नास्ति। व्यभिचारः नाम अनिष्टत्वं, या कापि समस्या नास्ति यदि आतः स्थाने अत्र विशेषणं न भवति, भवति चेदपि न भवति चेदपि। तदेव कथयति अग्रे, विवृणोति व्याख्याता। भस्त्राजाज्ञाशब्दानां सर्वनामत्वाभाव किमुक्तं सर्वनामत्वाभावेन भस्त्राजाज्ञाशब्दानां सर्वनामत्वस्य अभावेन इति विगृह्य मया उच्यमानं वर्तते। सर्वनामत्वाभावेन अकजनर्हतया
अकच् तु न भवति खलु, ते सर्वनामशब्दाः न वर्तन्ते। तर्हि कप्रत्ययान्ततया, तर्हि कप्रत्ययः एव वक्तव्यः यदि एतस्य सूत्रस्य प्रवृत्तिः तत्र दर्शनीया भस्त्रिषाजाज्ञा इत्यस्य। तर्हि तेषु केणः इति ह्रस्वसम्पन्नस्य अतः आत्स्थानिकत्वनियमेन, तत्र केणः इत्यनेन तद् आदौ टाप् भवति, तदनन्तरं केणः इत्यनेन ह्रस्वः भवति, एवं खलु। तदनन्तरं पुनः स्वार्थकप्रत्ययान्तात् टाप् भवति, एवं खलु। तर्हि अतः आत्स्थानिकत्वनियमेन तद्विशेषणवैयर्थ्यादित्यर्थः। नाम तत्र तु निश्चयेन आकारः आब्रूपः भवत्येव, यतोहि तस्मात् तत्र स्वार्थे कप्रत्ययः खलु विधीयते। अतः तस्य केणः इत्यनेन ह्रस्वोऽपि भवत्येव, वा न वा? तर्हि पुनः यदा तत्र स्थितिः सुतरां सा लभ्यते एव, तर्हि आतस्थाने इति वक्तव्यस्य अपेक्षा का अस्ति? अपेक्षैव नास्ति खलु। अतः वृथा अनुवृत्तिः न स्वीकर्तव्या। स्वा इत्येतदर्थम् अनुवृत्तिः स्वीक्रियते चेत् पर्याप्तं। तेन एषु इष्टेषु स्थलेषु स्वका इति यदा संज्ञा भवति, निःस्वका इति यदा उपसर्जनत्वं भवति, तत्र विकल्पेन इत्वार्थं तत्र स्वाशब्दस्य आतः स्थाने इति विशेषणत्वम् अथवा अनुवृत्तिः स्वाशब्देन तत्र स्वाशब्दार्थं स्वीकर्तव्या। यत्र तु उपसर्जनत्वं भवति, क्षन्तव्यः, सर्वनामत्वं भवति, तत्र तु आतस्थाने इति न लभ्यते इति कृत्वा स्वतः एव तत्र नित्यतयैव इत्वमपि उपलब्धं भवति इति कश्चन विशेषः। सम्यक्। इदानीमग्रे पुनः केचन विशेषाः उच्यमानाः वर्तन्ते, एतत् सम्बद्धाः एव। कथयति? ननु आतः स्थाने इत्यनुवृत्तं स्वशब्दस्य अतः विशेषणम् अस्तु, तस्यैव विशेषणं भवति इति उक्तं खलु। नाम अस्तु, कश्चन पक्षः आरभ्यमाणः अस्ति, अतः एवं वदन्नस्ति व्याख्याता। तावता आत्मीयायां स्विका इत्यत्र इत्वविकल्पशङ्कायाः किमायातम् इत्यत आह स्वशब्दस्त्विति। मूले पश्यन्तु। स्वशब्दस्तु अनुपसर्जनम् आत्मीयवाची अकजर्ः, तदा तत्र अकच् भवत्येव। तस्य फलं तदेव नित्यतया तत्र इत्वं भवति इति भावः। तदेव कथयति अग्रे, विवृणोति व्याख्यातः। अनुपसर्जन आत्मीयवाची स्वशब्दस्तु सर्वनामत्वात् अकजर्हः अतस्तदकारस्य आतस्थानिकत्वाभावात् न प्रकृतसूत्रेण विकल्पशङ्का, किन्तु प्रत्ययस्थात्कात् पूर्वस्यादिदाप्यसुप इति नित्यमेव इत्वमित्यर्थः। एतं विषयमहं पूर्वमेव मध्ये मध्ये कथयन्नस्मि श्रोतॄणां भवतां सारल्याय। यद्यपि प्रथमतया यदि कश्चन पठति व्याख्यामेतां नितान्तं भ्रान्तः भवति, परन्तु अतः एव भवतां सारल्यार्थं पूर्वं मध्ये मध्ये मया अयं विषयः उक्तः। सम्यक्। अग्रे कथयति, ननु स्वशब्दस्य आत्मा आत्मीयज्ञातिधनवाचिनः आत्मीयायाम् उदाहरणत्वाभावे अपि आत्मज्ञातिधनवाचिनः तस्य उदाहरणत्वसम्भवात् स्वशब्दग्रहणं संज्ञोपसर्जनार्थम् इति अनुपपन्नम् इत्यत आह। नाम इदानीम् अत्र एषः पूर्वपक्षः सम्यक्तया अवगन्तव्यः, तदा एव अग्रिमं समाधानमपि अवगतं भविष्यति। सम्यक्। तत्र मूले किमुक्तम्? अर्थान्तरे तु न स्त्री संज्ञोपसर्जनीभूतस्तु कप्रत्ययान्तत्वात् भवत्युदाहरणं। तद्विषये अपि चर्चा भविष्यति। पुनः एतं पूर्वपक्षं पुनः पठामः। ननु इत्यतः, ननु स्वशब्दस्य आत्मा आत्मीयज्ञातिधनवाचिनः, नाम एतेषु अर्थेषु स्वशब्दः भवति यः
तस्य आत्मीयायाम् उदाहरणत्वाभावे अपि नाम आत्मीयायां गम्यमानायाम् उदाहरणत्वस्य अभावः भवति नाम उदाहरणं न श्रूयते नाम न तथा न आत्मीयायाम् उदाहरणत्वाभावे नाम आत्मीयायां यदा सः शब्दः प्रयुज्यते स्वशब्दः अथवा स्वा इति तदा अस्य सूत्रस्य तदुदाहरणं न भवति नित्यतैव अत्र इत्थं भवति इति सद्यः एव अस्माभिः प्रतिपादितं सम्यक् कथयति आत्मज्ञातिधनवाचिनः तस्य उदाहरणत्वसम्भवात् तर्हि आत्मवाची ज्ञातिवाची धनवाची इत्यादिषु अर्थेषु ये भवन्ति तदा तु उदाहरणत्वं भवितुम् तदा तु अस्य सूत्रस्य स्वाशब्दः उदाहरणभूतः भवितुम् अर्हत्येव खलु कथयति सम्भवात् स्वशब्दग्रहणं संज्ञोपसर्जनार्थम् इति अनुपपन्नं तर्हि कथं वा भवता अत्र निर्णीतं यत् स्वशब्दः अत्र संज्ञाभूतः अथवा उपसर्जनभूतः भवति तदैव इत्थविकल्पः इति कथं वा निर्णीतं वा न वा इत्यतः अतः कथयति अर्थान्तरे न तु स्त्री इति नाम तत्र आत्मज्ञातिधनवाचिषु अर्थेषु स्त्रीलिङ्गमेव न भवति तत्पूर्वमेव स्पष्टीकृतं वर्तते अतः एव जागरूकतया आरम्भे एव व्याख्याता कोशप्रामाण्यपूर्वकम् इदं बोधितवान् यत् आदौ एव स्पष्टीकृतवान् यत् व्याख्यातारः क्षन्तव्य श्रोतारः अपि अत्र आदौ एव स्पष्टीकरणं प्राप्नुवन्तु यत् कस्मिन् अर्थे अयं शब्दः कस्मिन् लिङ्गे भवति इति समीचीनम् अतः तत्र कथयति अग्रे किम् तर्हि अयं सिद्धान्तः कथम् उपपाद्यते यतोहि तत्र आत्माज्ञातिधनवाची अर्थः वर्तते तदा तु उदाहरणम् अस्य सूत्रस्य भवितुमर्हति विकल्पेन इत्थं भवितुमर्हत्येव खलु इति चेत् तदेव अर्थान्तरे तु न स्त्री इत्युक्तं कथयति आत्मज्ञातिधनेषु स्वशब्दः न स्त्रीलिङ्गः तत्र तु अस्य स्त्रीलिङ्गत्वमेव नास्ति इत्युक्तं वा न वा इति ततः अग्रे कथयति उदाहृतकोशरीत्या आत्मज्ञातिवाचिनः स्वशब्दस्य नित्यपुल्लिङ्गत्वात् तदा तत्र पुल्लिङ्गत्वमेव भवति अग्रे कथयति धनवाचिनस्तस्य पुन्नपुंसकलिङ्गत्वात् च इत्यर्थः ततः अग्रे उक्तं तथा च टापि परे इत्वस्य अभावात् नोदाहरणत्वप्रसक्तिः इति यदा टाप् परतः भवति तदा इत्वस्य अभावात् नाम इत्वमेव न भवति तर्हि उदाहरणस्य प्राप्तिरेव नास्ति नाम तत्र स्त्रीत्वमेव न भवति तर्हि टाबादयोपि न भवन्ति इति अतः इत्वप्रसङ्गोऽपि न भवति इति भावः कथयति प्रत्ययस्थात् कात् पूर्वस्यादिदाप्यसुपः इत्यतः आपि इति अनुवृत्तेः इति भावः नाम ततः अत्र आपि इत्यपि अनुवर्तते अतः स्त्रीलिङ्गे प्रत्येकम् उदाहरणस्य विद्यमानत्वम् अपेक्षितम् इति भावः वा न वा कथयति इदमुपलक्षणं नाम एवं रीत्या अत्र आपि इति अनुवृत्या एषा सर्वापि व्यवस्था ज्ञायते भोः इति सम्यक् अग्रे कथयति आत्मनि वाच्ये स्वशब्दस्य सर्वनामत्वेन अकजर्हतया तदकारस्य आत्स्थानिकत्वाभावाच्च इत्यपि द्रष्टव्यं एषोऽपि सिद्धान्तः अत्र स्वीकर्तव्यः पठितः अयं सिद्धान्तः पठितः अस्माभिः नाम तदेव आत्मनि वाच्ये तस्य सर्वनामत्वं भवत्येव तदा चेत् अकज प्रत्ययः अपि तत्र आगच्छत्येव अकज यदि आगतः अकजः यः अकारः सः तु आतः स्थानेन लब्धः भवति न लब्धः भवति इति कृत्वा तत्र नित्यतया एव इत्थं भवति इति भावः एषापि व्यवस्था अत्र द्रष्टव्या इति अर्थः कथयति ननु अग्रे इदानीं पुनः कश्चन पक्षः उपस्थाप्यते ननु संज्ञोपसर्जनीभूतस्यापि स्वशब्दस्य कथम् उदाहरणत्वम्
इति। संज्ञोपसर्जनी भूतः यः स्वशब्दः वर्तते तस्य उदाहरणत्वं कथं भवति इति। तदग्रे उक्तं तस्याप्यकचि किमुक्तं संज्ञोपसर्जनीभूतस्यापि स्वशब्दस्य तस्य यदस्माभिः उदाहरणं पूर्वम् उक्तमेव नाम स्वका स्विका निस्वका निस्विका एवं रीत्या द्विधा उदाहरणानि नाम इत्थविकल्पः भवितुमर्हति तत्र आक्षिप्यमाणं वर्तते कथयति तस्यापि अकचि तदकारस्य आत्स्थानिकत्वाभावात् इत्यत आह नाम तस्यापि अकच् स्यात् अकचि च सति तद् आतः स्थाने अकारः लभ्येत सम्यक् परन्तु तत्र सर्वनामत्वमेव नास्ति तर्हि अकजपि कुतः भवेत् एवं खलु अतः तदेव अग्रे वदन् समाधानं कथयति इत्यतः संज्ञोपसर्जनीभूतस्त्विति मूले उक्तं पश्यन्तु संज्ञोपसर्जनीभूतस्तु कप्रत्ययान्तत्वात् भवत्युदाहरणम् तत्र तु कप्रत्ययः आगच्छति टावन्तात् कप्रत्ययः विधीयते अतः केणः इत्यनेन ह्रस्वः भवति अतः तत्र विकल्पेन इत्थं भस्त्रीराजाज्ञा इत्यनेन भवति इति भावः तत्रैव व्याख्याता कथयति संज्ञोपसर्जनीभूतस्य स्वशब्दस्य असर्वनामतया नाम सर्वनामसंज्ञा न भवति इति अकजनर्हत्वेन नाम अकज तत्र अनर्हो भवति स्वशब्दात् सुबन्तात् स्वार्थिके कप्रत्यये सुब्लुकि पुनष्टापि केणः इति ह्रस्वापन्नस्य अतः आत्स्थानिकतया भवत्युदाहरणमित्यर्थः तत्र तु उदाहरणं भवत्येव इति भावः अग्रे उक्तं न च अन्तर्वर्ति सुपः परष्टाविति शङ्क्यं केन व्यवधानादिति भावना ककारेण व्यवधानं तत्र वर्तते अतः तत्र परतः टाप् अस्ति इति न चिन्तनीयम् एषः विषयः पूर्वमपि चर्चितः एवं खलु कथयति अग्रे तदेवं भस्त्रीषाजाज्ञाद्वास्वानि पूर्वाणामपि इत्यत्र आतः स्थाने इत्यनुवृत्तस्य स्वशब्दे अन्वयलाभात् स्वशब्दावयवस्य आत्स्थानिकस्य अतः इद्वा स्यादिति लब्धम् एवं रीत्या अर्थः लब्धः भवति तस्य प्रयोजनम् आह एवञ्च कथयति एवञ्च मूले एवञ्च आत्मीयायां स्विका इति आत्मीयार्थे तु तत्र तद् अकच् भवति नित्यतैव सर्वनामसंज्ञा भवति इत्युक्तं खलु अतः तत्र तु स्विका इत्येव रूपं तदेव कथयति व्याख्याताग्रे व्याख्यानम् अस्ति उक्तरीत्या स्वशब्दे आतस्थानिकस्य एव अतः इत्वविकल्पात् आत्मीयायां स्वशब्दस्य सर्वनामत्वात् पुनः पठामि उक्तरीत्या स्वशब्दे आत्स्थानिकस्य एव अतः इत्वविकल्पात् आत्मीयायां स्वशब्दस्य सर्वनामत्वात् अकचि एव तदाकारस्य आत्स्थानिकत्वाभावात् नाम तत्र विद्यमानः यः आकारः सः अकारः यः सः आतः स्थाने नागतः भवति इत्वविकल्प अप्राप्तौ नाम इत्वस्य विकल्पः अपि न प्राप्तः भवति इति कृत्वा प्रत्ययस्थातकात्पूर्वस्य यादिदाप्यसुभ इति नित्यमेव इत्वमित्यर्थः अतः स्विका परमस्विका इत्येव उदाहरणं परमस्विका इत्यत्रापि अनुपसर्जनत्वमेव वर्तते अर्थात् गौणत्वं नास्ति कुतः कर्मधारयः अस्ति अतः सम्यक् इत्युक्तम् अपि च तर्हि स्वशब्दपक्षे उदाहरणं किं तद् पूर्वं व्याख्यातं खलु अग्रे वक्ष्यते निस्वका निस्विका इति वदिष्यति सर्वान्ते वदिष्यति एवं खलु मूले सर्वान्ते वदिष्यति व्याख्यासु तु अस्माभिः पठितमेव तद् नामत्वं यदा भवति संज्ञात्वं यदा भवति तदापि स्वका स्विका संज्ञाभावः यदा भवति तदापि निस्वका निस्विका नाम उपसर्जनत्वम् अर्थात् गौणत्वं यदा भवति तदापि एवं रीत्या रूपद्वयं सर्वत्रापि लभ्यते इति भावः
समीचीनं। हा, अग्रे कथयति तदेवं प्रत्युदाहरणान्युक्त्वा, नाम तदेव स्विका परमस्विका इति प्रत्युदाहरणमेव अस्ति अस्य सूत्रस्य कृते, यतोहि नित्यतया इत्थं भवति। अतः पूर्वं प्रत्युदाहरणद्वयमुक्तं किं तत्र अनेशक परमेशक, अत्र न भवत्येव इत्थम् एवं खलु इति अस्ति। तदेव भस्त्राग्रहण उपसर्जनार्थं तत्र तु भस्त्राग्रहणस्य प्रयोजनं सिद्धम्। अतः एतावता मूले यत्किमपि उक्तं, यानि कानि अपि उदाहरणानि उक्तानि तानि वस्तुतः प्रत्युदाहरणानि एव सन्ति। उदाहरणानि तु अधुना कथयति, तदेव वदन्नस्ति व्याख्याता। तदेवं भस्त्रैराजाज्ञा द्वास्वानय पूर्वाणामपि इति नैव ततः अपि उक्तं खलु, क्व गता सा पङ्क्तिः? आम्, तदेवं प्रत्युदाहरणानि उक्त्वा उदाहरणान्यः, नाम उदाहरणानि अधुना कथयति। अतः तत्र निर्भस्त्रका निर्भस्त्रिका इति भस्त्राशब्दस्य उदाहरणं सर्वादौ कथयति। एवं खलु, तत्र कथयति भस्त्रायाः निष्क्रान्तः इति विग्रहे निरादयः क्रान्ताद्यर्थे पञ्चम्याः इति समासे, इदं वार्तिकमग्रे पठिष्यते। गोस्त्रियोरुपसर्जनस्य इति ह्रस्वत्वे पुनष्टापि समासात् सौ का स्थितिः जायते? निर्भस्त्रासु, कप्रत्यये निर्भस्त्राकसु, केणः इति ह्रस्वः निर्भस्त्राक् निर्भस्त्रक, तदेव निर्भस्त्रकशब्दात् पुनष्टापि निर्भस्त्रक आ सवर्णदीर्घे निर्भस्त्रका शब्दः, तदेव विशिष्टत्वात् सुप्रत्ययः यः आगतः भवति तस्यापि हल्ज्ञानिना लोपः भवति अन्ते इति भावः। अतः एवं रीत्या अयं शब्दः अपि सिद्धः भवति। समीचीनं। ततः अग्रे कथयति तत्र प्रत्ययस्थात्कात् इति नित्यम् इत्वे प्राप्ते अनेन विकल्पे निर्भस्त्रिका निर्भस्त्रका इदं रूपद्वयं मूलेपि प्रदत्तं वर्तते। इति रूपद्वयं, नाम एवं प्रकारेण अत्र रूपद्वयं लब्धं भवति। सम्यक्। ततः केन व्यवधानात् न सुपः परष्टाबिति, केन अर्थात् क इति प्रत्ययेन इति भावः, केन व्यवधानात् सुपः परष्टाबिति भावः इति, केन न सुपः पर, एवमेव केन व्यवधानं, नाम क इति प्रत्ययेन अत्र व्यवधानं कृतं भवति, अतः सुपः परः अत्र टापन्न भवति इति भावः। अतः विकल्पेन इत्वं प्रवर्तते एव इति। समीचीनम्। एषका एषिका इति रूपद्वयं लब्धम्। क्षन्तव्यं, निर्भस्त्रका निर्भस्त्रिका इति रूपद्वयं लब्धम्। ततः एषका एषिका इत्यस्ति। कथयति अकथि एतकत् शब्दात् सुः इति। एवं खलु, ततोस्ससावनन्त्ययोः इति सत्वम् एसकद् सु षत्वम् आदेशप्रत्ययोः एसकद् सु त्यदाद्यत्वम् एसका आसु पररूपम् एसका सु टाप् एसका आसु प्रत्ययस्थातकात् इति नित्यम् इत्थं बाधित्वा इत्थविकल्पः इति भावः। तेन नित्यतया इत्थं प्राप्यमाणमासीत्, परन्तु एतेन सूत्रेण नैव एतेन सूत्रेण इत्थस्य विकल्पः क्रियते। सम्यक्। अतः एषका एषिका इति रूपद्वयं भवति इति भावः। सम्यक्। ततः
ननु अकचि एतकद् शब्दात् स्त्रियाम् औजसादिषु एतिके एतिकाः इत्यादौ नित्यम् इत्थम् इष्यते। ओह, तथापि अस्ति वा? एवं नाम अकचि अकचि सति नाम अकच् यदा क्रियते तदा एतकद् नाम एतकद् शब्दः एव सिद्धः भवति। स्त्रीलिङ्गे औजसादिषु नाम औजस् इत्यादिषु प्रत्ययेषु परतः एतिके एतिकाः इत्यादौ नित्यतया इत्थमपेक्षितं। कथयति तद्बाधित्वा एतेन विकल्पः स्याद् इत्यत आह कृतशत्वेति इति। एवम् अयमपि महत्त्वपूर्णः विषयः अस्ति। एकवचने एव विकल्पः, द्वित्वे बहुवचने च नास्ति। तत्र तु तदेव एतिके एतिकाः इति रूपद्वयमेव अपेक्षितम्। एतकाः एतके एतकाः इति पक्षे नापेक्षितम्। अतः उच्यते कृतशत्वे इति मूले उक्तं खलु कृतशत्वनिर्देशान् इह विकल्पः इति। नाम सूत्रे कृतशत्वस्य एषा इति शब्दस्य निर्देशः कृतः वर्तते। भस्त्रैषा दाज्ञा भस्त्रा एषा एवं रीत्या तदेव कथयति भस्त्रै तज्ञा स्वा एषा इति अनुक्त्वा एतदिति शब्दः एव पठ्यते स्म यदि तर्हि का हानिः तदेव कथयति इति वक्तव्ये। एषा इति कृतशत्वनिर्देशात् औजसादिषु षत्वाभावात् न इत्त्वविकल्पः इति भावः। यस्मिन् षत्वेन दृश्यमानः वर्तते एवं खलु। एतत् शब्दः यः वर्तते तस्य षकारः यत्र श्रूयमाणः भवति यस्मिन् वचने यस्यां च विभक्तौ तत्रैव इत्त्वविकल्पः, अन्यथा नित्यतया अत्र इत्त्वमेव इत्युच्यते। अतः कारणम् एव अस्ति यत् तत्र द्विवचने बहुवचने च तत्र इत्त्वविकल्पः न भवति, परन्तु नित्यैव इत्त्वं भवति। अतः एतिके एतिकाः इति भवति मानवः। तत्र नाम वयं च प्रक्रियानुरोधेन एतत् ज्ञातुं शक्नुमः एव यत् कत्र क्व षकारः भवति। तदोस्सावनन्त्ययोः इति सौपरतः एव भवति। औपरतः जसि परतः वा एवं खलु न सुतरां भवति। अमि परतः औटि परतः इत्यादिषु अपि सुतरां न भवति इति। सम्यक्। तर्हि अयमपि कश्चन विशेषः अत्र उक्तः। एकवचने एव इत्त्वविकल्पः अस्ति, द्विवचने बहुवचने च इत्त्वविकल्पः नास्ति इति भावः। एवमेव अग्रे अपि सर्वत्र तत्र तत्र अस्माभिः द्रष्टव्यम् एवं खलु। एतत् शब्दस्य रूपेषु अपि इदं चिन्तनीयं। सम्यक्। ततः भस्त्रा एषा एतत् शब्दद्वयसम्बद्धम् उदाहरणम् उक्तम्। इदं तृतीयं किमस्ति? अजा इत्यस्ति। तृतीयशब्दः अजा अस्ति सूत्रे। तत्र कथयति अजा अजिकेति इति। तत्रापि रूपद्वयं भवति। तत्र उच्यते अजाशब्दात् कः नाम क इति प्रत्ययो भवति। अजाक ह्रस्वः केन केणः। अजक पुनष्टाप् अजक सवर्णदीर्घः तत्र टाप् भवति खलु एवम् अजका इति लभ्यते। इत्त्वविकल्पः नाम विकल्पेन इत्त्वं भवति। तदेव एकस्मिन् पक्षे अजका इति भवति, अपरस्मिन् पक्षे अजिका इति च भवति खलु। अजा इत्यस्य च अर्थः अस्माभिः ज्ञायते एव। आम्। ततः नाम तदेव प्राणिविशेषस्यापि नाम वर्तते अजा इति। अथवा यस्याः
उत्पत्तिरेव न भवति, जायत्वमेव न भवति, सापि अजा इति भवितुम् अर्हति। न जायते इति अजा इति। सम्यक्। इति एतदुदाहरणमादाय कश्चन विशेषः। इदानीम् अत्र अग्रे उदाहरणं यद्वर्तते तत्र व्याख्याता इङ्गितं कुर्वन् अस्ति, तच्च एवं ज्ञका ज्ञिका इति कथयति। ज्ञाधातोः इगुपधज्ञा प्रीकिरः कः इति अग्रे पठिष्यते अस्माभिः। इति कः नाम एतेन कः प्रत्ययः भवति। क एतस्य इति अवशिष्यते, एवं खलु। ककारस्य इति संज्ञा भवति, ज्ञा इति स्थितिः जायते। अग्रे कथयति आतो लोपे इति च इति आल्लोपः। ज्ञा इत्यत्र विद्यमानः यः आकारः अस्ति तस्य लोपः भवति। ज्ञ ज्ञ इति जायते। अग्रे उच्यते स्त्रियाम् अदन्तत्वात् टाप्। अतः ज्ञा इति आयाति, सवर्णदीर्घः, तदेव ज्ञ सवर्णदीर्घः ज्ञा। आम्, ज्ञाशब्दात् सुबन्तात् कः। इदानीं ज्ञा इति शब्दः सम्पन्नः, न तु धातुः। अतः सुबन्तात् कप् प्रत्ययः भवति। ज्ञाका सुब्लुक्। केणः इति ह्रस्वः, ज्ञका इति पुनष्टा ज्ञका सवर्णदीर्घः। ज्ञका इत्यवस्थायां सवर्णदीर्घः इत्यर्थः। ज्ञका इत्विकल्प इति भावः। अतः ज्ञका ज्ञिका इति रूपद्वयं भवति। सम्यक्। ततः अग्रे रूपद्वयम् इतोपि वर्तते। द्वके द्विके। यतोहि भस्त्रा एषा भस्त्रेषा ज्ञा द्वा, इदानीं द्वा इत्यस्ति। द्वा एषा इत्यनयोः सपूर्वयोः इत्वन्न इति पूर्वं पठितं खलु अस्माभिः। अत्र तु इत्वं भवति। कथयति अकचि द्वकि शब्दः स्त्रियामौङ्गी त्यदाद्यत्वम्। एवं खलु। द्वकि औ त्यदाद्यत्वं द्वक औ। एवं खलु। अत्रापि पररूपं कथयति, अपेक्षा नास्ति खलु। द्वकि, यतोहि ककारात् परतः इकारः अस्ति, अतः इदमपि भ्रान्तिवशादेव लिखितं। पररूपविषयः एव नास्ति। पूर्वमपि एकत्र लिखितवान् खलु, पठितम् अस्माभिः तत्रैव। अस्तु। अद्वके इत्यत्र पठितं भवतु। टाप्, एवं खलु। द्वक सवर्णदीर्घः द्वका इत्विकल्पः। तत्र द्विका द्वका इति भवति। औङषि, औङः स्थाने षि इति भवति। अतः द्विके द्वके द्विके, यतोहि नित्यद्विवचनान्तः एव खलु द्विशब्दः। अतः द्विके द्वके द्विके, इत्वपक्षे द्वके, इत्वा वहवपक्षे द्विके। केन? भस्त्रैषा ज्ञा इत्यनेन। तदेव आदुगुणः, नाम द्वक द्विक इत्यवस्थायाम् ई परतः भवति खलु। द्वक ई द्विक ई आदुगुणः इत्यनेन गुणः भवति। अतः द्वके द्विके इति रूपद्वयं लभ्यते इति भावः। तथा स्वशब्दः, तत्र पूर्वं सिद्धान्तः कृतः खलु। संज्ञाभूतः अथवा उपसर्जनीभूतः यदा भवति तदेव अत्र उदाहरणं भवति। यतोहि आतस्थाने इति यदनुवृत्तं तद् स्व इत्यनेन सह एव सम्बध्यते। अतः आतस्थाने लब्धः यः क भवति सः संज्ञात्वे वा उपसर्जनत्वे एव लभ्यते, सर्वनामत्वे तु न लभ्यते। यतोहि तत्र अकच् भवति। अकचः अकारस्तु सर्वनामत्वात्, अकचः अकारः तु आतः स्थाने विहितः न लब्धः भवति।
अतः एव निस्वका निस्विका इति कथयति। तदेव कथयति स्वस्याः निष्क्रान्तः इति विग्रहः। निरादयः इति समासः। निरादयः क्रान्ताद्यर्थे पञ्चम्या इत्यनेन समासः। उपसर्जनह्रस्वः। एवं खलु निस्वक इति जायते, निस्व इति जायते। टाप् निस्व आ सुप् निस्व आ निस्वा सुप् कप् प्रत्ययः स्वार्थे निस्वाक सुब्लुक् कप् प्रत्ययान्तात् पुनष्टापि निस्वाक आ केणः इत्यनेन ह्रस्वः अपि कर्तव्यः खलु, सः नोक्तः एतेन। अतः निस्वका इत्यत्र निस्व इत्यत्र यः आकारः यः अकारः सः आतस्थाने विहितः ह्रस्वभूतः, अतः इत्वविकल्पः भवति। अतः निस्वका निस्विका इति रूपद्वयं लभ्यते इति भावः। तर्हि एवं रीत्या अत्र भवति विग्रहः। नैव भवन्ति उदाहरणानि। अपि च व्याख्यायां तु स्मर्तव्यं पूर्वं कस्यचित् नाम भवति यदा स्वशब्दः तदपि उदाहरणम् अवगन्तव्यं। तद् व्याख्यात्र पूर्वमुदाहृतम्। अत्र मूले नोक्तं वर्तते किं स्वका स्विका इति। सर्वनाम्नः तु नित्यत एव इत्वं स्विका तच्च प्रत्युदाहरणत्वेन पूर्वम् एव व्याख्यातम् इत्यपि तत्र स्मर्तव्यम् इति अस्ति कश्चन विशेषः। निस्वका इत्यत्र तदेव निर् इत्यस्य रेफस्य विसर्गः भवति, तस्य विकल्पेन विसर्गः पक्षे सत्त्वमपि भवति वाशरी इत्यनेन तत् स्मर्तव्यम्। समीचीनं। ततः अग्रे अत्र सूत्रं भवति, तदधुना पठामः। तच्च भवति एवम्। अभाषितपुंस्काच्च इति इत्वविकल्पप्रपञ्चे अग्रिमम् इदं सूत्रं भवति। तत्र अभाषितपुंस्कात् इति पञ्चमी विभक्तेः एकवचनस्य रूपम् अथवा पदं भवति। तदनन्तरं च इति अग्रे वर्तते, इदं तु अव्ययं भवति। तत्र व्याख्याता विग्रहं कथयिष्यति। ततः पूर्वं व्याख्याता कथयन्नस्ति उदीचामातस्थाने यकपूर्वायाः इत्यतः उदीचामातस्थाने इति अनुवर्तते। अत् इत् इति च एवं खलु। तत्र प्रत्ययस्थात्कात् पूर्वस्यादिदाप्यसुपः इत्यतः अतः इत् इति च अनुवर्तते। एतत् पदद्वयम् अनुवर्तते इति भावः। भस्त्रैराजाज्ञाद्वास्वा नैपूर्वाणामपि इत्यतः नैपूर्वाणामपि इत्यपि सः सम्बन्धः सर्वोऽप्यत्र अवगन्तव्यः इति भावः। तत्र भाषितः पुमानीयेन सः भाषितपुंस्कः, न भाषितपुंस्कः अभाषितपुंस्कः। व्याख्यात्र तत् साक्षात् नया एव उच्यमानमस्ति। पश्यन्तु, अभाषितः पुमान् येन इति विग्रहः विहितस्य इति अध्याहार्यं तदाह एतस्मादिति। मूले सूत्रार्थः द्रष्टव्यः। एतस्माद् विहितस्य आतः स्थाने अतः इद्वा स्यात्। कस्मात्? अभाषितपुंस्कात् विहितः इति। सम्यक्। अभाषितपुंस्कात् इत्यर्थः अयकपूर्वार्थम् इदं वचनम् इति उच्यते। उदाहरणानि अग्रिमे पाठे द्रक्ष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च स्त्रीप्रत्ययप्रकरणस्यास्य अस्माकं क्रमे एषः त्रयोदशः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।